वेंकटपतेर्विष्णु परां प्रेयसी तद्वक्षस्थल नित्यवास रसिकां तत्क्षान्ति संवर्धिनी पद्मालंकृत पाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादि गुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल् मंगा पद्मनाभ प्रिया अलमेल् मंगा पद्मोद्भवा पाहि अलमेल् मंगा पद्मालया पाहि अलमेल् मंगा अलमेल् मंगा अलमेल् मंगा। निधत्वा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयातु। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयातु। श्री गुरुभ्यो नमः। ओम श्री पद्मावती देव्यै नमः। కళ్యాణోత్సవానికి వచ్చినటువంటి భక్తులందరికీ మరియు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ద్వారా వీక్షిస్తున్నటువంటి భక్త జన సముద్రమునకు శ్రీ పద్మావతి అమ్మవారి యొక్క ఆశీస్సులు. కళ్యాణోత్సవం జరుగుతున్నంతసేపు ఒకరితో ఒకరు మాట్లాడుకోకుండా అర్చకులు చేసేటువంటి విధి విధానాలను చూస్తూ స్వామివారి అమ్మవారి యొక్క కృపకు పాత్రులు కండి. మేము సంకల్పం చెప్తాము. సంకల్పం చెప్పినప్పుడు మీరు కూడా మనస్సులోనే సంకల్పించుకుంటూ మీ యొక్క గోత్రనామములు, మీకు కావలసినటువంటి వారి యొక్క గోత్రనామములు కూడా మనస్సులోనే సంకల్పించుకొని అమ్మవారి స్వామివారి యొక్క అనుగ్రహానికి పాత్రులు కండి. శుక్లాంబరధరం విష్ణుం జయవన్నం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వవిఘ్నోపశాంతయే. యశ్వద్వరదవక్తాక్షపారసజ్జాపరిష్ఠితం విఘ్నం నిఘ్నం చ దదతం విశ్వక్షీరం సమాక్షయే. గోవింద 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 అద్య శ్రీ భగవతో మహాపురుషస్య ఆద్య బ్రహ్మణా విజయ ప్రాప్తి శ్వేతవరహాః కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమ పాదే జంబోద్వీపే భట్టవర్షే భట్టఖండే మేరోః అశ్విన్నవర్తమానే వ్యవహారకే చాంద్రమానేన ప్రభవాది సత్య సంవత్సరాణాం మధ్యే శ్రీపరాభవనామ సంవత్సరే ఉత్తరాయణే వసంతఋతో వైశాఖమాసే కృష్ణపక్షే అష్టమ్యాయాం వాసరః వాసరస్తు భానువాసరస్తాయాం శుభనక్షత్ర ధనిష్ఠా నక్షత్రయుక్తాయాం శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అశ్వాం శుభదిదో శ్రీ భగవదాజ్ఞాయా భగవత్కైంకర్యరూపం శ్రీమన్నారాయణ ప్రీత్యర్థం శ్రీభోగ శ్రీనివాస సమేత శ్రీ పద్మావతి దివ్య శ్రీచరణారవిందయోః రాజరాష్ట్ర అభివృద్ధ్యర్థం లోకక్షేమాభివృద్ధ్యర్థం సర్వేషాం మహాజనానాం శ్రీమత్సేనవేన విజాయిరారోగ్య అష్ట ఐశ్వర్యామృద్యత్తం ధర్మార్థకామమోక్ష చతుర్బిలబలపరుషార్థజిత్యత్తం ఇష్టకామ్యార్థజిత్యత్తం మనోవాంఛదాబలపున్నబలసిద్ధ్యత్తం రాజద్వారే
सर्वकार्यानुकूल सिद्ध्यर्थम श्री पद्मावती परिपूर्णगणाक्ष सिद्ध्यर्थम श्री पद्मावती दिव्य श्री चरणारविंदयोः प्रातः काल कल्याणोत्सवांग आचार्य मुखेन कारयिष्ये इति संकल्प्य श्री श्रीवत्सांकितम हृदय भावयामि। भक्तजनों, भागवत प्रियों, दर्शकों एवं श्रोताओं, आज इस दिव्य पावन अवसर पर, रविवार के शुभ अवसर पर भगवती जो पद्मावती देवी हैं, जो साक्षात महालक्ष्मी हैं, उनके दिव्य क्षेत्र जो तिरुशुखपुरी है, वैसे दिव्य क्षेत्र तिरुचानूरू से हम यह प्रत्यक्ष प्रसारण श्री वेंकटेश्वरा भक्ति चैनल हिंदी प्रसारण के माध्यम से कर पा रहे हैं। भगवती पद्मावती देवी जो साक्षात महालक्ष्मी की स्वरूपिणी है, जगन्माता वीरलक्ष्मी के रूप में इस दिव्य क्षेत्र में विराज रही हैं। उन दिव्य भगवती के विशेष अलौकिक दर्शन का यहाँ पर हमें दिव्य सौभाग्य प्राप्त हो रहे हैं। वह भगवती भगवान श्री श्रीनिवास मूर्ति के तप से प्रसन्न होते हुए जो सूर्य नारायण स्वामी हैं, उनके द्वारा दिया गया एक दिव्य फल स्वरूपिणी है भगवती। वैसे दिव्य स्वामिनी यहाँ इस दिव्य क्षेत्र में प्रातःकाल के शुभ अवसर पर नित्य कल्याण उत्सव के विशेष क्रम में भगवती अपने कल्याणोत्सव में वधू के रूप में विराज रही हैं। उनसे विवाह हेतु भगवान स्वयं साक्षात श्री महाविष्णु स्वरूप जो वैकुंठ का त्याग कर इस पृथ्वी मंडल पर पहुँचे हैं, वैसे दिव्य स्वामी भगवत श्री श्रीनिवास मूर्ति यहाँ पर भोग श्रीनिवास मूर्ति के रूप में, नित्य कल्याण चक्रवर्ती के रूप में यहाँ आलय के अर्चकों द्वारा दिए गए प्रत्येक कैंकर्य को स्वीकारते हुए यहाँ पर विराज रहे हैं। तथा भक्तजनों, भगवान वेंकटेश्वर स्वामी दिव्य सिंहासन पर चतुर्भुजधारी होते हुए शंख चक्र वरानम्र लसत करतलाय नमः जैसे कहा जाता है, उनके दिव्य अष्टोत्तर शतनामावली के दिव्य क्रम में, वैसे ही भगवान अतिलावण्य स्वरूप को धारण करते हुए शंख चक्र वरद एवं कटिमुद्रा को धारण करते हुए हम भक्तों को दर्शन दे रहे हैं। भगवती जो सर्वज्ञे सर्ववरदे सर्वमंगलदायिनी सर्वसंपद सम्मानिते देवी पद्मावती नमोस्तुते, जो भगवती सर्वज्ञा है, जो सर्वसम्मानिता है, जो सकल विध अवस्थाओं में जिनको सम्मान प्राप्त होते हैं, वैसे दिव्य स्वामिनी भगवती जो सर्वमंगलदायिनी, जो देवी मंगल स्वरूप होते हुए समस्त मंगलकारी जो चिन्ह होते हैं उनको धारण करते हुए समग्र विश्व में जो व्याप्त होते हुए मंगल तत्वों को जो प्रदान करे, वैसे दिव्य भगवती श्री पद्मावती को हम प्रणाम करते हैं। वह स्वामिनी जो हैं सहस्र दल पद्मस्ते कोटि चंद्र निभानने जैसे कहा जाता है, भगवती स्वयं सहस्र दलों से युक्त एक पद्म के समान है तथा वह पद्म जो कोटि चंद्रों के आभा से सुसंपन्न है, वैसे दिव्य स्वामिनी भगवती का यहाँ पर विशेष आगमन वधू के रूप में हुआ है। तथा आचार्यों द्वारा श्री वैष्णव पांचरात्र आगमों का अनुसरण करते हुए विशेष रूप से इस दिव्य कैंकरी की परिपूर्ति करते हुए श्री विश्वक्सेन आराधना, श्री वरुण भगवान का आवाहन करते हुए कलश में विशेष पूजन आदि क्रियाएं करते हुए पुण्याह वचन आदि दिव्य कार्यक्रम तथा विशेष रूप से भगवान श्री वेंकटेश्वर स्वामी को समर्पित करते हुए यहाँ इस दिव्य क्षेत्र में रक्षा सूत्रों का पूजन, ब्रह्मसूत्रों का पूजन आदि दिव्य क्रियाएं यहाँ पर उनको समर्पित होंगे। भक्तजनों, भगवान जो अनंत हैं, जो विशेष रूप से शेष का रूप धारण करते हुए शेषनाग जी का जो अनंत तल्प के रूप में भगवान विष्णु के शयन जो मुद्रा है उसको जो उस मुद्रा को जो सहाय करते हैं, जिन पर भगवान स्वयं विराजते हैं, वैसे दिव्य भगवान अनंत जी का आवाहन उन रक्षा सूत्रों में करते हुए समग्र सृष्टि का रक्षा करते हैं। दर्शन करिए इस महान कल्याणोत्सव का एवं पुण्य पाइए। ओम नमो वेंकटेशाय।
वैश्वानरो रश्मिभिर्मा पुनातु वातप्राणेने शिरोमयो भूः या वा पृथिवी पयसा पयोभिः ऋतावरी यज्ञये मा पुनीताम् बृहद्भिः सवितस्त्रिभिः वरिशिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमाम् एन देवा अपुनता एनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतगुंरसम् सर्वगुं सपूतमश्नाति स्वधितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संभृतगुंरसम् तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मधूदकम् पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतं हितं पावमानीर्दिशन्तु नः इमल्लोकमधो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितम् येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयम् तेन ब्रह्मविदो भयं पूतं ब्रह्म पुनीमहे इन्द्रस्तु नेति सह मा पुनातु सोमस्वस्त्या वरुणः समीक्ष्या यमो राजा प्रभृणाभिः पुनातु मां जातवेदा मूर्जयं च पुनातु भूर्भुवः स्वः तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो अस्तु द्विपदे सञ्जतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। श्रीगुरुभ्यो नमः हरिः ओम् सन्नो देवीरभिष्टाय आपो भवन्तु पीतये संजोरभिश्रावन्तु नः ॐ अम्बयो यञ्चिद्भाविर्जामयो अध्वरीयतां पृञ्जतेर्मधुनापयाः
अमोर्या उपसूर्येयाभिर्वा सूर्यः सह तानो हिन्वन्त्वध्वरम् अपो देवीरुपह्वजे यत्र गावः पिबन्ति नः सिन्धुभ्यः कर्तुं हविः अप्स्वा अन्तरमृतामप्सुभे एषजम् अपामुतप्रशस्तिभिरस्वा भवाधवाजिनो गावो भवधवाजिनीः आपो हिष्ठामायो भवस्ताना ऊर्जे दाधातना महेरणाय चक्षासे यो वशिवता मोरसस्तस्या भाजयते हनाः उशतीरीव मातराः तस्मा अरङ्गमामभो यस्य क्षयाय जिन्वाथा आपो जनयाथा जनः ईशानावार्याणां क्षयन्तेश्चर्षणीनाम् अपोया चामि भेषजम् अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषज अग्निं च विश्वशम्भुवम् आपप्रणीतभेषजं वरूधं तन्वे हे मम सन्न आपो धन्वन्याः स्मो सन्त्वा नोप्याः सन्नक्षणित्रिमा आपस्समुया कुम्भ आभृता शिवानः सन्तु वार्षिकीः तुवानमग्न आवाहयातु धानं किमीदिनं तुं हि ते एव वन्दितो हन्तादस्योर्बभूविथा आद्यस्य परमे स्थिञ्जाता वेदस्तनो वसन्ने अग्ने एतौलस्य प्रासानयातु धानान् विलापयाम् विलापन्तु यातु धाना अतृणो ये किमीदिनाः अधेदमग्नेनो हविरिन्द्रश्च प्रतिहर्यतम् अग्निपूर्व आराभतां प्रेन्द्रो नदतु बाहुमान् ब्रवीतु सर्वो यातु मानयमस्मि येत्यां पश्यामते वीर्यं जातवेदः प्रणो ब्रूहि यातु धानान्नुचक्षः त्वया सर्वे परितप्ता पुरस्तात्त आयन्तु प्रब्रुवाणावुपेदम् आराभस्त्वजातवेदोऽस्माकार्थाय जज्ञिते दूतो नो अग्ने भूत्वा यातु धानान् विलापयाम् त्वमग्ने यातु धानानुपाबद्धां यहावाह अधे येषामिन्द्रो वज्रेणापि शीर्षाणि वृश्चतु इदं हविर्यातु धानान्नदीफेणामिवावाहत् य इदं स्त्रीपुमानकार्यहसस्तुवतां जनाः अयं स्तुवान आगामदिमं स्म प्रतिहर्यतां बृहस्पते वसे लब्ध्वाग्निशो मा विविध्यतं यातु धानश्च सोमपजहि प्रजान्नयस्व च निस्तुवानस्यापाताय परमक्ष्युतावारं यत्र येषामग्ने जनीमा निवेत्थगुः आसतामत्रिणां जातवेदः तां स्त्वं ब्रह्माणा वावृधानो जज्ञे येषां तदतरहामग्ने अस्मिन् वसवसावोधारयन्त्विन्द्रपूटावरुणो मित्रो अग्निः निममादित्या उत विश्वे च देवा उत्तारस्मिन् ज्योतिषधारयन्तु नश्च ते एवा प्रसिज्योतिरस्तु सूर्यो अग्निरुतवाहिरण्यं सपत्ना अस्मदधारे भवन्तु तमन्नाकमधीरोहयेमम् येनेन्द्राय समभारपयांशुत्तमेन ब्रह्माणा जातवेदः तेन त्वमग्न इह वर्धयेमं सा जातानां श्रेष्ठ्याम् आथे एकेरम् ऐरां यज्ञमुतवर्गोदेहं राजस्फोटां मुतचित्तान्यज्ञे रत्ना अस्मदधारे भवन्तु तमन्नाकमधीरोहयेमम् अयं देवानामसुरो विराजति वचाहि सत्यावरुणस्य राज्ञाः ततस्परिब्रह्माणा सादान उग्रस्यामण्योरिति मन्नायामि नमस्ते राजन्वरुणास्तु मण्डभे विश्वं शुक्रनिजकेटी दृग्धं सहस्रामण्यान् प्रसोवामि साकं सतं जीवाति शरदस्तवायं यदुपक्थान् रोतं जिह्वया वृजिनं बहु राज्ञस्त्वा सत्यधर्मणो मुञ्चामि वरुणादहं मुञ्चामि त्वा वैश्वानरादर्णवान्माहतस्परे जातानुग्रेहवादब्रह्मचापाचिकीहिनः वषट्ते भूषण्णस्मिन् सूता आवर्यमाहोता कृणोतु वेथाः शिश्रातान्नार्युतप्राजाता विपर्वाणि जहतां सूतवा
चतस्रो दिवप्रयसश्चतस्रो भूम्या उत देवागर्भं समैरजन्तं योर्नवन्तु सूतावे सूताव्योर्नोतु वियोनिं हापयामसि श्रद्धया आशोषणे त्वमवत्वं विष्कले सृजा नेवा मांसेन पीवासनेवा मज्जस्वाहातम् अवेत पृष्ठसेवालं सुने जरायवत्तवेव जरायुपद्युतां विदेभिरद्विमेहानं वियोनिं विगवीनीके विमातरं च पुत्रं च विकौमारं जरायुना वा जरायुपद्यतां यथा वातो यथा मनो यथा पतन्ति पक्षिणाः एवात्तं दासमाससाकं जरायुना पता वा जरायुपद्यतां जरायुज प्रथम उत्सृजो वृषा वा तभ्रजा स्तनयन्नेति वृष्ट्या स नो मृडाति तन्वारुजुगो रुजञ्जये कमोजस्त्रेधा विचक्रमे अङ्गे अङ्गे शोचिषा शिश्रजानं नामस्यन्तस्त्वा हविषा विधेम अङ्कान् सामङ्कान् हविषा विधेम यो अग्राभीत् पर्वा स्याग्रभीत मुञ्चसेर्शक्त्यावतकासये एनं परस्पररा विवेशायो अस्या यो अभ्रजा वा तजायश्चतुष्णो वनस्पतीन् त्यजतां पर्वातांश्च सम्मे परस्मै गात्राय समस्तवा राजमे सम्मे चतुर्भ्यो अङ्गेभ्यः समस्तु तन्वे हे मम नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते अस्तस्माने येन दूढासे अस्यासि नमस्ते प्रवतो न पाद्यतस्तपस्तमोहासि प्रणया आनस्तनोभ्यो मयस्तोकेभ्यस्कृधि प्रवातो न पान्नमा एवास्तुभ्यन्नमस्ते हेतजे तपोषे च कृण्मः विद्मते धाम परमं गुहायुत्सामुद्रे अन्तर्निहितासिनाभिः यान् त्वा देवा असृजन्त विश्वइषं कृण्भान असानाय धृष्टुं सा नो मृडविदधे गृणाना तस्यै एते नमो अस्तु देवी भगामस्यावर्च आदिश्यधे वृक्षादेव सृजं महाबुद्ध इव पर्वतोज्योग्विश्वास्ताम् एता ते राजन् कन्या वधून्नधूयतां जमां सा मातर्वज्जतां गृहेधो भ्रातरधो पितुः एता ते एकलपारा चिन्तामूले परे दद्मसि योक्तविश्वासा आसेरष्टस्तमोऽप्यात् असीतस्य ते ब्रह्माणा कश्यपस्य गयस्य च अन्तः कोशमेव जामयोऽपि नश्यामि ते भगं संस्रावन्तु सिन्धावस्संवाताः सम्पातत्रिणाः इमं यज्ञं प्रतिवो मे जुषन्तां संश्राव्येन हविषा जुहोमि इहैव हवमायातम यः संश्रावण उतेमं वर्धयता गिरः इहैतु सर्वो यः पशुरस्मिन् तिष्ठतु या रजिः ये नदीनां समुद्रवन्त्युत्साहसस्तमक्षीताः तेभिर्मेतर्वैः संश्रावैर्धनं संश्रावयामसि ये सर्पिषः संस्रवन्ति क्षीरस्याचोदकस्या च तेभिर्मेतर्वैः संश्रावैर्धनं संश्रावयामसि ये एमाभास्यां रात्रिमुदस्थिर्राजमत्रिणाः अग्निस्त्रियो यातः स अस्मभ्यमधिब्रवत् सीतायाध्याहवरो न सीताजाग्निरुपावति सीतं इन्द्रप्रायच्छत्तदङ्गयातु चातान्नम् इदं विष्कन्धं दहत इदं बाधते अत्रिणाः अनेन विश्वासदहेया जातानि पिशाच्याः यदि नोगां हंस यज्ञस्तं यदि पूरुषं तेन विद्या मो यथा नोऽसो अवीरः अमूर्यायन्ति योषिताः ॐ दोषो गाय बृहद्गाय जुमत्थेः आधर्वणस्तु हि देवं साभितारम् तमस्ति यो अन्तःसिन्धो सूनुः सत्यस्तजुवा नमद्रो घवाचं सुसेवं सखा नो देवः साविता सा विषमृता निभूरि उभे सुष्टुते सुगातावे इन्द्राय सोमा मृत्विजः सुनोता च धावत स्तोतुर्यो वच शृणवद्धवं च मे
आयं विसन्तीन्द्रावो वयो न वृक्षमन्धासः विरप्सन् विमृधो ओजिहिरक्षस्विनीः सुनोता सोभपाप्ने सोममिन्द्राय वज्रणे युवाते तेजानस्तपूरुष्टुतः पातन्न इन्द्राभूषणादे दिप्पान्तो मरुदाः अपान्नपाच्चिन्धवस्तप्तपातनम् पातो नो विष्णोर्हृताद्योः पातान्नोऽद्यावा पृथिवी अभिष्टाये पातग्राभा पातु सोमो नो अम्हासः पातो नो देवी सुभगा सरस्वती पात्वग्निस्तिवा ये अस्य पायवाः पातान्नो देवास्विना शुभस्पदे उषासा नक्तोतना उरिष्यताम् अपान्नपादभिः गयस्तचिद्देवत्वष्टर्वर्धय सर्वता आदये त्वष्टा मे देव्यं वच पर्जन्यो ब्रह्माणस्पतिः पुत्रैर्भ्रातृभिरदितरुन्नुपातनो दुष्टरं त्रायामान्नं सहाह अंशो भगो वरो नो मित्रो अर्यमादिति पान्तु मरुताः अपान्नपाच्छिन्धवस्तप्तपादनपातु नो विष्णुहृदद्योः पातान्नोऽद्याव पृथिवी अभिष्णाये पातुग्राव पातु सोमो नो अम्हासः पातु नो देवी सुभगा सरस्वती पात्वग्निस्थिवा ये अस्य पायवाः पातान्नो देवाश्विना शुभस्पते उषासा नक्तोतना उरुष्यताम् अपान्नपादभिः कृते गयस्तचिद्देवत्वष्टर्वर्धय सर्वता आदये त्वष्टा मे देव्यं वच पर्जन्यो ब्रह्माणस्पतेः पुत्रैर्भ्रातृभिरदितरुन्नुपातनो दुष्टरं त्रायामानं सहाह अंशो भगो वरो नो मित्रो अर्यमादिति पान्तु मरुताः अपतश्च द्वेषो गमेदभिकृतो यावयच्छत्रुमन्तीतं धिये समस्विनः प्रावादन्न उरुष्याण उरुज्वन्न प्रायुच्छन् जो औष्पदर्यावयादुच्छुनाय उदेनमुत्तरन्नयाग्ने घृतेनाहुत समे एनं वर्चासास्तुज प्रजया आज बहुं क्रोधि इन्द्रेमं प्रातरं क्रोधि च जाता नामसद्वसि राजस्फोटे एन संश्रोज देवातावे जरसे एनय यस्या कृण्वो हविर्गृहे तमग्ने वर्धया त्वं तस्मै सोमो अधिप्रवदयं च ब्रह्माणस्पतेः योऽस्मान् ब्रह्मणस्पते देवो अभिमन्याते सर्वं तन्रन्धयासि मे यजमानाय सन्वते यो नः सोमसु संसिनो दुःशंस आदिदेशति वज्रेणास्य मुखे एजहितं पिष्टो अपायते यो नः सोमाभिदासाति सनाभिर्यश्च निश्याः अपतश्च बलन्तिरं महे वज्रोर्वा धत्मना एना सोमादेति पथा मित्रा वायञ्च द्रुहाः तेना नो वसागाहि एना सोमसा हञ्जासूरान् रन्धयासिनः तेन नो अधिवोचित एन देव असुराणामोजां च वृणीध्वं तेन नः शर्मा यच्छत यथा वृक्षं लिपूजातमन्तं पारिषस्त्वजे एव परिष्वजस्त्वमां तथा मां कामिन्यसो यथा मन्नापागा असाः यथा आदुपर्णप्रपतन् पक्षो निहन्ति भूम्याम् एवा निहन्मिते मनो यथा मां कामिन्यसो यथा मन्नापागा असाः धेमे द्यावा पृथिवी सद्य पर्येत सूर्याः एवा पर्ये एमिते मनो यथा मां कामिन्यसो यथा मन्नापागा असाः वाञ्छा मे तन्वाहं बाधो वाञ्छाक्षो वाञ्छासख्यो अक्षो केशामान्ते कामे न शुष्यन्तु मम त्वादोषनिस्तृशं कृणोमि हृदयस्तृशं यथा मम कृतावसो मम चित्तमुपायासि यासां नाभिरारेघ्रान्नं हृदि संवनानं कृतं गावो घृतस्या मातरो मुं संवानयन्तु मे पृथिव्ये श्रोत्राय वनस्पतिभ्योऽग्नये धीपतये स्वाहा प्राणायान्तरिक्षाय वयोभ्यो वायवे धीपतये स्वाहा दिवे चक्षुषे नक्षत्रेभ्यः सूर्य
याधीपतये स्वाहा समेमस्वत्थ आरूढस्तत्रापं सुवानं कृतं तद्वै पुत्रस्य वेदानं तत्स्त्रीष्वाभारामसि पुंसि वैरेतो भवति तत्स्त्रिया मनोशिच्यते तद्वै पुत्रस्य वेदानं तत्प्रजापातिरब्रवीत् प्रजापातिरणो मतस्थने बाल्याचे क्लपत् स्त्रैषु ऊजमण्यत्र दधत्पुमां समुदधदिह परिद्यामे वसूर्यो हि एनां जनेमागमं रात्रि जगादिवाण्यध्वंसात् तेना आते वारये विषं मध्वा आवृञ्जे नद्या पर्वाता गिरजो मधु मधुपर्ष्णे सीपा आलासमास्ने अस्तु संहृदे नमो देववधेभ्यो नमो राजवधेभ्यः अधो ये विश्वानां वधास्तेभ्यो मृत्यो नमो ओऽस्तु ते नमस्ते अधिवाकाय परावाकाय ते नमः सुमत्ये मृत्यो ते नमो दुर्मत्तेता इदं नमः नमस्ते यातु धानेभ्यो नमस्ते भेषजेभ्यः नमस्ते मृत्योमूलेभ्यो ब्राह्मणेभ्य इदं नमः अस्थिस्रं सम्पारस्रं समास्थितं हृदयामयं बलासं सर्वं नाशयाङ्गेष्ठ यश्च पर्वासु निर्बलासं बलासिनाः क्षिणोमि मुष्टिरं जाथं छिनद्यस्य बन्धनं मूलामुर्वार्वा इव निर्बालासेतप्रपाता शृङ्गस्सी शुको जाथ अथो इडा इव हायनोपद्राक्यवीरः उत्तमो अस्योटाधीनां तव वृक्षा उपस्तजाः उपस्थिरस्तु सोऽस्माकं यो अस्मान् अभिददाति तेषां सा वृक्षाणां विवाहं भूयासमुत्तमः आबयो अनाबयो रसस्त उग्र आबयो आते एकरम्भमत्मते विहक्लो नामाते पिता मदावाते नामाते माता सहेन त्वमासि यस्त्वमात्मा नमावायः तौवीलिके वे एलया वायमै एलव एलयेत् बभ्रश्च बभ्रकर्णश्चापे एहि निराल अलसाला असि पूर्वा अशिलाञ्जालाश्चुत्तरा नीलागलसाला यथेयं पृथिवी महीभूतानां गर्भमादधे एवाते ध्रेतां गर्भो अनुसूतं सवितवे यथेयं पृथिवी महीदाधारेमान् वनस्पतेन एवाते ध्रेतां गर्भो अनुसूतं सवितवे यथेयं पृथिवी महीदाधार पर्वतान् गिरीन् एवाते ध्रेतां गर्भो अनुसूतं सवितवे यथेयं पृथिवी महीदाधार विष्ठितं जगात् एवाते ध्रेतां गर्भो अनुसूतं सवितवे ईर्ष्याजाध्राजं प्रथमां प्राथमस्या उतापाराम् अग्निं हृदय्याहं शोकं तन्ते निर्वापयामसि यथा भूमिर्मृतमानामृतान् मृतमानस्तरां यथोतममृषो मना एवेर्ष्योर्मृतं मनाः अधो यत्ते हृदि श्रुतं मानस्कं पातयिष्णुकं तदस्त एर्ष्यां मुञ्चामि निरोष्मानं द्रुतेरिव पुनन्तु मा देवजना पुनन्तु मना बोधिय पुनन्तु विश्वा भूतानि पवामानः पुनातु मां पवामानः पुनातु मा कृत्वे दक्षाय देवसे अधो अरिष्टता आदये उभाभ्यां देवसवितः पवित्रेण सवेना च अस्मान् पुनेः चक्षासे अग्नेरीवाश्च दहात एति सुष्मिना उतेव मत्तो विलपन्नपायते अन्यमस्मदिच्छतु किञ्चिदव्रतस्तपर्वधाय नमो अस्तु तक्मने नमो रुद्राय नमो अस्तु तक्मने नमो राज्ञे वरुणाय त्विषीमते नमो दिवे नमः पृथिव्यै नम ओषाधीभ्यः अयं यो अभिशोचयिष्टुर्विश्वा रूपाणि हरिता कृणोति तस्मै ते ऋणाय बभ्रवे नमः कृणोमि वन्याय तक्मने इमायास्तिस्रपृथिवीस्तासां भूमिरुत्तम तासामधित्वचो अहं भेषजं समूजग्रभं श्रेष्ठामसि भेषजानां वसिष्ठं वीरुधानां सोमो भगा इव यामेषु देवेषु वरुणो यथा रेवातीरणा धुरस्सिषा सवस्सिषा सत्था
उतस्थके सदृम्हाणि रथोह केशवर्धानीः कृष्णं नियानं हराय सुपर्णा अपोवसा नादिवमुत्पातन्ति त आवावृत्रं सदा न द्रुतस्यादिद्घृतेन पृथिवीं योदुः पयस्वते कृणथाप ओषाधे शिवा एदे जाथा मरुतोर्रुक्मवक्षसः ऊर्जं च तत्रासमदं चापिन्वत यत्र नरो मरुतस्यञ्चथा मधु उदप्रुतो मरुतस्तां ईयर्त वृष्टिर्या विश्वा निवतस्पृणाति एजातिग्लः कन्ये एव तुन्नैरुं तुन्दाना पत्ये एव जाजा शुश्रूषेस्ततपसो दिवानक्तं च शुश्रूषीः वरेण्यकृतरहमपो देवीरुपह्वजे ओता आपकर्मण्या मुञ्जद्वितः प्रणीतये सद्य कृण्वन्त्वेतावे देवस्यास विदुःसवे कर्मा कृण्वन्तु मानुषाः शन्नो भवन्तु ओषाधे शिवाः हिमवात प्रस्रावन्ति सिन्धौ समः सङ्गमः आपोऽहमक्षं तद्देवीर्ददन् हृद्योतभेषजम् इन्मे अक्ष्योरादिद्योतपार्ष्ण्यो प्रपादोश्च यत् आपस्तत्सर्वं निष्कारन् भिषजां सुभीषक्तमाः सिन्धुपत्नीः सिन्धुराग्निस्तर्वया नद्या आस्थन दत्तनस्तस्या भेषजं तेना आवो भुनजामहे पञ्चाशजा पञ्चाशच्चा संयन्ति मन्या अभि इतस्ताः सर्वा नश्चन्तु भागा अपचितामिव सप्तजयास्तप्ततिश्चा संयन्ति ग्रैव्या अभि इतस्ताः सर्वा नश्चन्तु भागा अपचितामिव नवाचया नावतिश्चा संयन्ति स्कन्ध्या अभि इतस्ताः सर्वा नश्चन्तु भागा अपचितामिव अवामापापन्थजवसि सन्भ्रूढजासिनः आमा भद्रश्च लोके पापन्थेच्च विकृतं यो न पापन्नजः आसितमुत्वाजिहिमो वयं पथामनुव्यावर्तानेन्यं पाप्मानुपद्यताम् अन्यत्रास्मन्युच्छतसहस्राक्ष्यो अमर्त्यः यं द्वेषामतमृच्छतु यमुद्विष्णस्तमिज्जाहि देवाः कपोता इषितो इदिच्छन्दूतो निरुत्य इदमा जगामा तस्मा अर्चाम कृणवा मनिष्ठ्रोतिं सन्नो अस्तु द्विपदे सञ्चतुष्पदे शिवः कपोता इषितो नो अस्त्वनागा देवाश्च कुनो गृहन्नाः अग्निर्हि विप्रो जुषतां हविर्नः परे हेति पक्षिणी नो वृणक्तु हेति पक्षिणी न दाभात्यस्मानास्त्रि पदं कृणुते अग्निधाने शिवो गोभ्य उत पुरुषेभ्यो नो अस्तु मानो देवा यह हिंसेत् कपोताः रजा कपोतन्नदत प्रणोदमिषं वदन्तः परिगां नाजामः संलोभयं तोदिरितापदाने हित्वा न ऊर्जं प्रपादात् पथिष्ठः परिमे हेग्निमर्षित परिमे गामानेशत देवेष्वकृतस्रवक्क इमाौ आदाधर्षदे यप्राथमप्रवतामा ससादा बहुभ्यः पन्था मनुपस्पशानः यो होश्चेते द्विपदो यश्चतुष्पदस्तस्मै यमाय नमो अस्तु मृत्यवे अमून् हेतिः पातत्रणीन्येतु यदलोको वदाति मोघमेतत् यद्वा कपोतः पदमग्नौ कृणोति यो ते दूतोन्नीरुद इदमेतो प्राहितौ प्रहीतौ वा गृहन्नाः कपोतो लोकाभ्यामपादन्तदस्तु अवैरहत्या एदमापापत्यात् सुवीरताय इदमासा सद्यात् पराङ्गेव परा आवद परा आचीमनो संवतम् यथा आयमश्चत्वा गृहे रसं प्रातिचाकाश नाभूकं प्रतिचाकाशान् देवा इमं मधु नासं ज्योतं दिवं सरस्वत्या मधी मणावाचर्कृषुः इन्द्र आसीत् क्षीरापतिश्च तक्रातुक्कीनासा आसन् मरुतः सुदानावः यस्ते मदो वकेचो विकेचो जेनाभिहस्यं पुरुषं कृणोति
आरात्वदन्यावनानवृक्षत्वं सामि शतवल्साविरोह बृहत्बला चेतुभागे वर्षा वृद्धरुता आवरे माते वा पुत्रेभ्यो मृड केशेभ्यश्चमे आयङ्गौ पृष्णेरक्रमेत सादन्मातरं पुनः पितरं च प्रयन् स्वाहा अन्तश्चारतिरोचना अस्य प्राणादापानदः व्यख्यन्महिष स्वाहा त्रिंशद्धामा विराजति वाक्पातङ्गो आशिश्रियत् प्रतिवस्तोरहर्जुभिः अन्तर्दावे जुहुता स्वे एतत् यद्दिदीक्षे मनसा यच्च वाचा यद्वा प्राणैश्चक्षुषा यच्च श्रोत्रेण यद्रेतसा मिथुनेनाप्यात्मना अद्भ्यो लोकादधिरेते ज इन्द्रियं शुक्रादीक्षायै तपसो विमोचनीः आपो विमोक्त्रीर्मयि ते ज इन्द्रियं यदृचासां नायजुषा पशूनां चर्मन् हविषादिदीक्षे यच्छन्दोभिरोषधीभिर्वनस्पतौ अद्भ्यो लोकादधिरेते ज इन्द्रियं शुक्रादीक्षायै तपसो विमोचनीः आपो विमोक्त्रीर्मयि ते ज इन्द्रियं येन ब्रह्म येन क्षत्रं येनेन्द्राग्नी प्रजापतिः सोमो वरुणो येन राजा विश्वे देवा ऋषयो येन प्राणाः अद्भ्यो लोकादधिरेते ज इन्द्रियं शुक्रादीक्षायै तपसो विमोचनीः आपो विमोक्त्रीर्मयि ते ज इन्द्रियम् अपां पुष्पमस्योषधीनागं रसः सोमस्य प्रियं धाम अग्नेः प्रियतमगं हविस्वाहा अपां पुष्पमस्योषधीनागं रसः सोमस्य प्रियं धाम इन्द्रस्य प्रियतमगं हविस्वाहा अपां पुष्पमस्योषधीनागं रसः सोमस्य प्रियं धाम विश्वेषां देवानां प्रियतमगं हविस्वाहा वयगं सोमव्रते तव मनस्तनूषु पिप्रतः प्रजावन्तो अशीमहि देवेभ्यः पितृभ्यः स्वाहा सौम्येभ्यः पितृभ्यः स्वाहा कव्येभ्यः पितृभ्यः स्वाहा देवास इह मादयध्वं सौम्यास इह मादयध्वं कव्यास इह मादयध्वम् अनन्तरिताः पितरः सोम्याः सोमपीठात् अपैतु मृत्युरमृतन्न आगन् वैवस्वतो नो अभयं कृणोतु पर्णं वनस्पतेरिव अभिनश्यीयतागुं रयिः स च तान्नश्यचीपतिः परं मृत्यो अनुपरेहि पन्था यस्ते स्व इतरो देवयानात् चक्षुष्मते शृण्वते ते एब्रवीमि मानः प्रजागं रीरिषो मोतवीरान् इदमूनुश्रेयो वसानमागन्म यद्गोजिद्धनजिदश्वजिद्यत् पर्णं वनस्पतेरिव अभिनश्यीयतागं रयिः स च तान्नश्यचीपतिः साङ्ग्रहण्येष्ट्या यजते इमान् जनतागुं सङ्गृह्णानीति द्वादशारत्नीरशना भवति द्वादशमासा संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ग्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रानक्षत्रं भवति चित्रं वा एतत्कर्म यदश्वमेधः समृद्ध्यै पुण्यनामदेवयजनमध्यवस्यति पुण्यामेव तेन कीर्तिमभिजयति अपदाति नृत्विजः समावहन्त्या सुब्रह्मण्यायाः सुवर्गस्य लोकस्य समष्ट्यै
केशश्मश्रुवपते नखानि निकृन्तते दतो धावते स्नाति अहतं वासः परिधत्ते पाप्मनोपहत्यै वाचं यत्वोपवसति सुवर्गस्य लोकस्य गुप्त्यै रात्रिञ्जागरयन्त आसते सुवर्गस्य लोकस्य समष्ट्यै चतुष्टय्य आपो भवन्ति चतुष्षफो वा अश्वः प्राजापत्यः समृद्ध्यै तादिभ्यः समाभृता भवन्ति दिक्षु वा आपः अन्नं वा आपः अद्भ्यो वा अन्नं जायते यदेवाद्भ्योऽन्नं जायते तदवरुन्धे तासु ब्रह्मोदनं पचति रेत एव तद्दधाति चतुःशरावो भवति दिक्ष्वेव प्रतितिष्ठति उभयतो रुक्मौ भवतः उभयत एवास्मिन् रुचं दधाति उद्धरति श्रुतत्वाय सर्पिष्वान् भवति मेध्यत्वाय चत्वार आऋषेयाः प्राश्न्यन्ति दिशामेव ज्योतिषि जुहोति चत्वारि हिरण्यानि ददाति दिशामेव ज्योतिगृह्यवरुन्धे यदाज्यमुच्छिष्यते तस्मिन् रशनान्युनत्ति प्रजापतिर्वा ओदनः रेत आज्यं यदाज्ये रशनान्युनत्ति प्रजापतिमेव रेतसा समर्थयति दर्भमयी रशना भवति बहुवा एष कुचरो मेध्यमुपगच्छति यदश्वः पवित्रं वै दर्भाः यद्दर्भमयी रशना भवति पुनात्येवैनं पूतमेनं मेध्यमालभते अश्वस्य वा आलब्धस्य महिमोदक्रामत् समहर्त्विजः प्राविशत् तन्महर्त्विजां महर्त्विक्त्वं यन्महर्त्विजः प्राश्न्यन्ति महिमानमेवास्मिन् तद्दधति अश्वस्य वा आलब्धस्य रेत उदक्रामत् तत्सुवर्णगं हिरण्यमभवत् यत्सुवर्णगं हिरण्यं ददाति रेत एव तद्दधाति ओदने ददाति रेतो वा ओदनः रेतो हिरण्यं रेतसैवास्मिन् रेतो दधाति यो वै ब्रह्मणे देवेभ्यः प्रजापतये प्रतिप्रोच्याश्वं मेध्यं बध्नाति आदेवताभ्यो वृष्यते पापीयान् भवति यः प्रतिप्रोच्य न देवताभ्य आवृष्यते वसीयान् भवति यदाह ब्रह्मन्नश्वं मेध्यं भन्स्यामि देवेभ्यः प्रजापतये तेन राध्यासमिति ब्रह्म वै ब्रह्मा ब्रह्मण एव देवेभ्यः प्रजापतये प्रतिप्रोच्याश्वं मेध्यं बध्नाति न देवताभ्य आवृष्यते वसीयान् भवति देवस्य त्वा सवितुः प्रसव इति रशनामादत्ते प्रसूत्यै अश्विनोर्बाहुभ्यामित्याह अश्विनौ हि देवानामध्वर्यू आस्ता पूष्णो हस्ताभ्यामित्याहयत्यै व्यर्थं वा एतद्यज्ञस्य यदयजुष्केण क्रियते इमामगृह्णन् रशनामृतस्येत्यधिवदति यजुष्कृत्यै यज्ञस्य समृद्ध्यै तदाहुः द्वादशारत्नीरशना कर्तव्या त्रयोदशारत्नी ऋति ऋषभो वा एष ऋतूनां यत्संवत्सरः तस्य त्रयोदशो मासो विष्टपम् ऋषभ एष यज्ञानां यदश्वमेधः
यथा वा ऋषभस्य पिष्टपम् एवमेतस्य पिष्टपम् त्रयोदशमरत्निगं रशनायामुपादधाति यथ ऋषभस्य पिष्टपगं सग्गस्करोति तादृगेव तत् पूर्व आयुषि विदथेषु कव्येत्याह आयुरेवास्मिन् दधाति तया देवाः सुतमा बभूवुरित्याह भूतिमेवोपावर्तते ऋतस्य सामन्सरभारपन्तीत्याह सत्यं वा ऋतं सत्येनैवैनमृतेनारभते अभिधा असीत्याह तस्मादश्वमेधयाजी सर्वाणि भूतान्यभिभवति भुवनमसीत्याह भूमानमेवोपैति यन्तासीत्याह यन्तारमेवैनं करोति धर्तासीत्याह धर्तारमेवैनं करोति सोऽग्निं वै ईश्वानरमित्याह अग्नावेवैनं वैश्वानरे जुहोति सप्रथसमित्याह प्रजयैवैनं पशुभिः प्रथयति स्वाहाकृत इत्याह होम एवास्यैषः पृथिव्यामित्याह अस्यामेवैनं प्रतिष्ठापयति ज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयो वसीय आयत्सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागुस्तेजस्वानातपग्स्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
प्रजयैवैनं पशुभिः प्रथयति स्वाहा कृत इत्याह होम एवास्यैषः पृथिव्यामित्याह अस्यामेवैनं प्रतिष्ठापयति यन्ताराड्यन्तासि यमनो धर्तासि धरुण इत्याह रूपमेवास्यैतन्महिमानं व्याचष्टे कृष्ययित्वा क्षेमायत्वा रय्ययित्वा पोषायत्वेत्याह आशिषमेवैतामाशास्ते स्वगात्वा देवेभ्य इत्याह देवेभ्य एवैनग् स्वगा करोति स्वाहा त्वा प्रजापतय इत्याह प्राजापत्यो वा अश्वः यस्या एव देवताया आलभ्यते तयैवैनगं समर्थयति यः पितुरनुजायाः पुत्रः स पुरस्तान्नयति यो मातुरनुजायाः पुत्रः स पश्चान्नयति विश्वञ्च मेवास्मात् पाप्मानं विबृहतः यो अर्वन्तं जिघागं सतितमभ्यमीति वरुण इति श्वानं चतुरक्षं प्रसौति परोमर्तः परश्वेति शुनश्चतुरक्षस्य प्रहन्ति श्वेव वै पाप्मा भ्रातृव्यः पाप्मानमेवास्य भ्रातृव्यगं हन्ति सैध्रकं मुसलं भवति कर्म कर्मैवास्मै साधयति ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ